अथ श्री महात्रिपुरसुंदरी अष्टोत्तरशतनाम स्तोत्रम्। श्रीदेव्युवाच महात्रिपुरसुन्दर्याः शतनामानि साम्प्रतं कथ्यन्तां मे दयानाथ यद्यप्यस्ति तदा मयि। श्रीतामस उवाच शृणु चार्वङ्गि वक्ष्यामि सावधानावधारय यन्त्रोक्तं सर्वतन्त्रेषु अधुना निगदामि ते विनियोगः। अस्य श्रीत्रिपुरसुन्दरी शतनाम स्तोत्रस्य परं ब्रह्म ऋषिर्गायत्री छन्दो महात्रिपुरसुन्दरी देवता धर्मार्थकाममोक्षेषु जपे विनियोगः। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी शुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्षावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान्मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी
रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयोत्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्या श्रीविष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयोत्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि
शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी शुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा
परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्या श्रीविष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः
ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी
पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान् मद्यपानात् सिद्धिहानिः पदे पदे ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः
त्रिसन्ध्यं कमलेक्षणे लक्षावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान्मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्षावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान्मद्यपानात् सिद्धिहानिः पदे पदे। ॐ महामाया महादेवी मेनका मेघगर्जिनी मोहिनी हरिणाक्षी च हारिणी हरवल्लभा हरिपूज्या हराराध्या हेरा हेमवती हरा हेमरूपा च हेमा च हेमाभरणभूषिता रङ्गिणी रङ्गरूपा च राधा वृन्दावनेश्वरी कलावलवती बाला बालिका वेशधारिणी वयस्था वेशधा चैव विद्याश्री विष्णुपूजिता वियद्गङ्गा व्योमगङ्गा विशाला विश्वमोहिनी रङ्गिणी रङ्गणीया च रणभूमिकतालया पूता पवित्रा परमा परा पुण्या विभूषणा पुण्यनाम्नी पापहन्त्री पापारिः पापनाशिनी पुण्यदा पुण्यकीर्तिश्च पुण्यश्लोका च पावनी रूपमाला रूपवती
रसावेशपरिच्छदा रक्षणी रक्षणीया च रुक्ममाला विभूषणा रसरूपा रसोल्लासा रसानघपरिच्छदा रम्भा रामा च रम्या च रमणी रामपूजिता सौभाग्या सुवशा साध्वी सत्या सत्यस्वरूपिणी त्रिगुणा त्रिगुणाराध्या त्रिवेदी त्रिगुणेश्वरी त्रिमूर्तिस्त्रिदशाराध्या त्रयो त्रिदिवसुन्दरी सुखदा सुमुखी सुभ्रुः सुवेशी वेशधारिणी आनन्दानन्दिनी नन्दा परमानन्दरूपिणी ईश्वरी ईश्वराराध्या रक्तपद्मसमप्रभा रकारम्या रक्तदेहा रमणी ब्रह्ममोहिनी योगिनीनां स्वरूपा च ब्रह्माण्डजननी परा नामाक्षरा समुद्धृत्य दशनाम इतीरितं छन्दोस्य च प्रवक्ष्यामि शृणु पार्वती सारदे दशधा मन्त्रमुच्चार्य ततश्छन्दः पठेत् सुधीः ततः स्तोत्रं पठित्वा तु सर्वसिद्धीश्वरः कलौ भवत्येव न सन्देहः त्रिसन्ध्यं कमलेक्षणे लक्ष्यावर्तनमात्रेण अष्टैश्वर्यमयो भवेत् मद्यं च मैथुनं भद्रे परयोनौ परित्यजेत् परयोनौ महेशानि रेतः पातं च वर्जयेत् रेतः पातान्मद्यपानात् सिद्धिहानिः पदे पदे श्रीकाली विलासतन्त्रे महात्रिपुरसुन्दरी अष्टोत्तरशतनाम स्तोत्रम् अथ श्रीत्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदां अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां
पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेवितां अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां
नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदां अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदां अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं
पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे
देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदां अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणा पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदां अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं श्रीत्रिपुरसुन्दरी स्तोत्रम्। अथ श्रीचन्द्रघण्टास्तोत्रम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टा यशस्विनीम्। ॐ श्रीचन्द्रघण्टायै नमः। ध्यानं समर्पयामि।
आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री
इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभपराम् अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् श्रीचन्द्रघण्टास्तोत्रम्।